पदपरिचयः अपि च उच्चारणं। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। यस्य ज्ञानदया सिन्धोः ध महाप्राणः अगाध ध महाप्राणः अनघा घ महाप्राणः सेव्यतामक्षयो धीराः ध महाप्राणः धीराः स विसर्गः अस्ति, विसर्गस्य स्थाने सकारः भवति। धीराः सश्रिये धीराः सश्रिये चामृताय च। अत्र चामृताय इति न वक्तव्यं, चामृताय। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च।